स इषु हस्तैस् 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 स निषङ्गिभिर् स निषङ्गिभिर् स निषङ्गिभिर् स निषङ्गिभिर् स निषङ्गिभिर् स निषङ्गिभिर् स इषु हस्तैस् स निषङ्गिभिर् स इषु हस्तैस् स निषङ्गिभिर् वशीषग्गुष्षष्टा वशीसग्गुष्षष्टा वशीषग्गुष्षष्टा वशीसग्गुष्षष्टा वशीषग्गुष्षष्टा वशीसग्गुष्षष्टा सयुध इन्द्रो गणेन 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 वशीषग्गुष्षष्टा सयुध इन्द्रो गणेन वशीसग्गुष्षष्टा सयुध इन्द्रो गणेन स इषु हस्तैः स निषङ्गिभिर्वशीषग्गुष्षष्टा सयुध इन्द्रो गणेन स इषु हस्तैः स निषङ्गिभिर्वशीसग्गुष्षष्टा सयुध इन्द्रो गणेन स इषु हस्तैः स निषङ्गिभिर्वशीषग्गुष्षष्टा सयुध इन्द्रो गणेन स इषु हस्तैः स निषङ्गिभिर्वशीसग्गुष्षष्टा सयुध इन्द्रो गणेन स इषु हस्तैः स निषङ्गिभिर्वशीषग्गुष्षष्टा सयुध इन्द्रो गणेन स इषु हस्तैः स निषङ्गिभिर्वशीसग्गुष्षष्टा सयुध इन्द्रो गणेन स इषु हस्तैः स निषङ्गिभिर्वशीषग्गुष्षष्टा सयुध इन्द्रो गणेन स इषु हस्तैः स निषङ्गिभिर्वशीसग्गुष्षष्टा सयुध इन्द्रो गणेन स इषु हस्तैः स निषङ्गिभिर्वशीषग्गुष्षष्टा सयुध इन्द्रो गणेन स इषु हस्तैः स निषङ्गिभिर्वशीसग्गुष्षष्टा सयुध इन्द्रो गणेन स इषु हस्तैः स निषङ्गिभिर्वशीषग्गुष्षष्टा सयुध इन्द्रो गणेन स इषु हस्तैः स निषङ्गिभिर्वशीसग्गुष्षष्टा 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 सयुध इन्द्रो गणेन सगुं सृष्टजित्सो सगुं सृष्टजित्सो सगुं सृष्टजित्सो सगुं सृष्टजित्सो सगुं सृष्टजित्सो सगुं सृष्टजित्सो मपा बाहुषर्ध्योर् मपा बाहुषर्ध्योर् मपा बाहुषर्ध्योर् मपा बाहुषर्ध्योर् मपा बाहुषर्ध्योर् मपा बाहुषर्ध्योर् ध्वधन्वा प्रतिहिता
द्वधन्वा प्रतिहिता द्वधन्वा प्रतिहिता द्वधन्वा प्रतिहिता द्वधन्वा प्रतिहिताभिरस्ता द्वधन्वा प्रतिहिताभिरस्ता द्वधन्वा प्रतिहिताभिरस्ता द्वधन्वा प्रतिहिताभिरस्ता द्वधन्वा प्रतिहिताभिरस्ता द्वधन्वा प्रतिहिताभिरस्ता सगुं शिष्टजित्समपाबाहुषर्ध्यो सगुं शिष्टजित्सो मपाबाहुषर्ध्यो द्वधन्वा प्रतिहिताभिरस्ता द्वधन्वा प्रतिहिताभिरस्ता सगुं शिष्टजित्समपाबाहुषर्ध्यो द्वधन्वा प्रतिहिताभिरस्ता सगुं शिष्टजित्सो मपाबाहुषर्ध्यो द्वधन्वा प्रतिहिताभिरस्ता सगुं शिष्टजित्समपाबाहुषर्ध्यो द्वधन्वा प्रतिहिताभिरस्ता सगुं शिष्टजित्सो मपाबाहुषर्ध्यो द्वधन्वा प्रतिहिताभिरस्ता सगुं शिष्टजित्समपाबाहुषर्ध्यो द्वधन्वा प्रतिहिताभिरस्ता सगुं शिष्टजित्सो मपाबाहुषर्ध्यो द्वधन्वा प्रतिहिताभिरस्ता सगुं शिष्टजित्समपाबाहुषर्ध्यो द्वधन्वा प्रतिहिताभिरस्ता सगुं शिष्टजित्सो मपाबाहुषर्ध्यो द्वधन्वा प्रतिहिताभिरस्ता सगुं शिष्टजित्समपाबाहुषर्ध्यो द्वधन्वा प्रतिहिताभिरस्ता सगुं शिष्टजित्सो मपाबाहुषर्ध्यो द्वधन्वा प्रतिहिताभिरस्ता सगुं शिष्टजित्समपाबाहुषर्ध्यो द्वधन्वा प्रतिहिताभिरस्ता सगुं शिष्टजित्सो मपाबाहुषर्ध्यो द्वधन्वा प्रतिहिताभिरस्ता सगुं शिष्टजित्समपाबाहुषर्ध्यो द्वधन्वा प्रतिहिताभिरस्ता सगुं शिष्टजित्सो मपाबाहुषर्ध्यो द्वधन्वा प्रतिहिताभिरस्ता सगुं शिष्टजित्समपाबाहुषर्ध्यो द्वधन्वा प्रतिहिताभिरस्ता सगुं शिष्टजित्समपाबाहुषर्ध्यो द्वधन्वा प्रतिहिताभिरस्ता सगुं शिष्टजित्समपाबाहुषर्ध्यो द्वधन्वा प्रतिहिताभिरस्ता स इषु हस्तै स निषङ्गिभिर्वशी सग्गसृष्टा सयुध इन्द्रो गणेन सगुं शिष्टजित्सो मपाबाहुषर्ध्यो द्वधन्वा प्रतिहिताभिरस्ता स इषु हस्ते स निषङ्गिभिर्वशी सग्गस्रष्टा सयुध इन्द्रो गणेन सगुं शिष्टजित्समपाबाहुषर्ध्यो द्वधन्वा प्रतिहिताभिरस्ता स इषु हस्तै स निषङ्गिभिर्वशी सग्गस्रष्टा सयुध इन्द्रो गणेन सगुं शिष्टजित्समपाबाहुषर्ध्यो द्वधन्वा प्रतिहिताभिरस्ता आशिशिशानो वृषभो न युग्मो घनः क्षोभणश्चर्षणीना सङ्क्रन्दनो निमिष एकवीरः शतगुंसेना अजयत् साकमिन्द्रः सङ्क्रन्दनेन निमिषेण जिष्णुना
युत्कारेण दुश्चवनेन धृष्णुना तदिन्द्रेण जयत तत्सह द्वैयुधो नर इषुहस्तेन वृष्णा स इषुहस्तै स निषङ्गिभिर्वशी सग्गसृष्टा स युध इन्द्रो गणेन सगुं सृष्टजित् सोमपाबाहुषर्ध्योर्ध्वधन्वा प्रतिहिताभिरस्ता आशुशिशानो वृषभो न युध्मो घना गणः शोभनश्चर्षणीना सङ्क्रन्दनो निमिष एकवीरश्चतगुंसेन अजयत् साकमिन्द्रः सङ्क्रन्दनेनानिमिषेण जिष्णुना युत्कारेण जिश्चवनेन धृष्णुना तदिन्द्रेण जयत तत्सह द्वैयुधो नर इषुहस्तेन वृष्णा स इषुहस्ते स निषङ्गिभिर्वशी सग्स्रष्टा स युध इन्द्रो गणेन सगुं सृष्टचित् सोमपाबाहुषर्ध्यो द्वदन्वा प्रतिहिताभिरस्ता आशुशिशानो वृषभो न युध्मो घना घनः क्षोभनश्चर्षणीनाम् सङ्क्रन्दनो निमिष एकवीरः शतगुंसेन अजयत् साकमिन्द्रः सङ्क्रन्दनेनानिमिषेण जिष्णुना युत्कारेण दुश्चवनेन धृष्णुना तदिन्द्रेण जयत तत्सह द्वैयुधो नर इषुहस्तेन वृष्णा स इषुहस्तै स निषङ्गिभिर्वशी सग्स्रष्टा स युध इन्द्रो गणेन सगुं सृष्टजित् सोमपाबाहुषर्ध्यो द्वदन्वा प्रतिहिताभिरस्ता बृहस्पते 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 परिधि बृहस्पते परिधि बृहस्पते परिधि बृहस्पते परिधि यारथेन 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 बृहस्पते परिधि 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 यारथेन रक्षोहामित्रागम् रक्षोहामित्रागुम् रक्षोहामित्रागम् रक्षोहामित्रागुम् रक्षोहामित्रागम् रक्षोहामित्रागुम् अपबाधमानः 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 बृहस्पते परिधि यारथेन रक्षोहामित्रागम् बृहस्पते परिधि यारथेन रक्षोहामित्रागुम् अपबाधमानः अपबाधमानः बृहस्पते परिधि यारथेन रक्षोहामित्रागम् अपबाधमानः बृहस्पते परिधि यारथेन रक्षोहामित्रागुम् अपबाधमानः बृहस्पते परिधि यारथेन रक्षोहामित्रागम् अपबाधमानः बृहस्पते परिधि यारथेन रक्षोहामित्रागुम् अपबाधमानः
बृहस्पते परिदीयारथेन रक्षोहामित्रागुम् अपबाधमानः बृहस्पते परिदीयारथेन रक्षोहामित्रागुम् अपबाधमानः बृहस्पते परिदीयारथेन रक्षोहामित्रागुम् अपबाधमानः बृहस्पते परिदीयारथेन रक्षोहामित्रागुम् अपबाधमानः बृहस्पते परिदीयारथेन रक्षोहामित्रागुम् अपबाधमानः बृहस्पते परिदीयारथेन रक्षोहामित्रागुम् अपबाधमानः बृहस्पते परिदीयारथेन रक्षोहामित्रागुम् अपबाधमानः बृहस्पते परिदीयारथेन रक्षोहामित्रागुम् अपबाधमानः बृहस्पते परिदीयारथेन रक्षोहामित्रागुम् अपबाधमानः बृहस्पते परिदीयारथेन रक्षोहामित्रागुम् अपबाधमानः बृहस्पते परिदीयारथेन रक्षोहामित्रागुम् अपबाधमानः बृहस्पते परिदीयारथेन रक्षोहामित्रागुम् अपबाधमानः बृहस्पते परिदीयारथेन रक्षोहामित्रागुम् अपबाधमानः बृहस्पते परिदीयारथेन रक्षोहामित्रागुम् अपबाधमानः बृहस्पते परिदीयारथेन रक्षोहामित्रागुम् अपबाधमानः बृहस्पते परिदीयारथेन रक्षोहामित्रागुम् अपबाधमानः बृहस्पते परिदीयारथेन रक्षोहामित्रागुम् अपबाधमानः प्रभञ्जन् सेना प्रभञ्जन् सेना प्रभञ्जन् सेना प्रभञ्जन् सेना प्रभञ्जन् सेना प्रभञ्जन् सेना प्रमृणो युधाजयन् प्रमृणो युधाजयन् प्रमृणो युधाजयन् प्रमृणो युधाजयन् प्रमृणो युधाजयन् प्रमृणो युधाजयन् प्रभञ्जन् सेना प्रमृणो युधाजयन् प्रभञ्जन् सेना प्रमृणो युधाजयन् प्रभञ्जन् सेना प्रमृणो युधाजयन् प्रभञ्जन् सेना प्रमृणो युधाजयन् नस्माकमे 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 नस्माकमेध्यविता रथानाम् नस्माकमेध्यविता रथानाम् नस्माकमेध्यविता रथानाम् नस्माकमेध्यविता रथानाम् नस्माकमेध्यविता रथानाम् नस्माकमेध्यविता रथानाम् प्रभञ्जन् सेना प्रमृणो युधाजयन् प्रभञ्जन् सेना प्रमृणो युधाजयन् नस्माकमेध्यविता रथानाम् नस्माकमेध्यविता रथानाम् प्रभञ्जन् सेना प्रमृणो युधाजयन् नस्माकमेध्यविता रथानाम् प्रभञ्जन् सेना प्रमृणो युधाजयन् नस्माकमेध्यविता रथानाम्
प्रभञ्जन् सेनाः प्रवृणो युधाजयन्नस्माकमेध्य विदारथानाम् प्रभञ्जन् सेनाः प्रवृणो युधाजयन्नस्माकमेध्य वितारथानाम् प्रभञ्जन् सेनाः प्रवृणो युधाजयन्नस्माकमेध्य विदारथानाम् प्रभञ्जन् सेनाः प्रवृणो युधाजयन्नस्माकमेध्य वितारथानाम् प्रभञ्जन् सेनाः प्रवृणो युधाजयन्नस्माकमेध्य विदारथानाम् प्रभञ्जन् सेनाः प्रवृणो युधाजयन्नस्माकमेध्य वितारथानाम् प्रभञ्जन् सेनाः प्रवृणो युधाजयन्नस्माकमेध्य विदारथानाम् प्रभञ्जन् सेनाः प्रवृणो युधाजयन्नस्माकमेध्य वितारथानाम् प्रभञ्जन् सेनाः प्रवृणो युधाजयन्नस्माकमेध्य विदारथानाम् प्रभञ्जन् सेनाः प्रवृणो युधाजयन्नस्माकमेध्य वितारथानाम् प्रभञ्जन् सेनाः प्रवृणो युधाजयन्नस्माकमेध्य विदारथानाम् प्रभञ्जन् सेनाः प्रवृणो युधाजयन्नस्माकमेध्य वितारथानाम् प्रभञ्जन् सेनाः प्रवृणो युधाजयन्नस्माकमेध्य विदारथानाम् प्रभञ्जन् सेनाः प्रवृणो युधाजयन्नस्माकमेध्य वितारथानाम् प्रभञ्जन् सेनाः प्रवृणो युधाजयन्नस्माकमेध्य विदारथानाम् प्रभञ्जन् सेनाः प्रवृणो युधाजयन्नस्माकमेध्य विदारथानाम् प्रभञ्जन् सेनाः प्रवृणो युधाजयन्नस्माकमेध्य विदारथानाम् बृहस्पते परिदीयारथेन रक्षोहामित्राकुम् अपबाधमानः प्रभञ्जन् सेनाः प्रवृणो युधाजयन्नस्माकमेध्य वितारथानाम् बृहस्पते परिदीयारथेन रक्षोहामित्रागुम् अपबाधमानः प्रभञ्जन् सेनाः प्रवृणो युधाजयन्नस्माकमेध्य विदारथानाम् बृहस्पते परिदीयारथेन रक्षोहामित्रागुम् अपबाधमानः प्रभञ्जन् सेनाः प्रवृणो युधाजयन्नस्माकमेध्य विदारथानाम् सैषु हस्तैः शनिशङ्गिभिर्वशे सग्रस्रष्टा सयुध इन्द्रो गणेन सगुं सृष्टजित् सोमपाबाहुषद्यो ऊर्ध्वदन्वा प्रतिहिता विरस्ता बृहस्पते परिदीयारथेन रक्षोहामित्रागुम् अपबाधमानः प्रभञ्जन् सेनाः प्रवृणो युधाजयन्नस्माकमेध्य वितारथानाम् स इषु हस्तैः शनिशङ्घिभिर्वशी सग्रस्रष्टा सयुध इन्द्रो गणेन सगुं सृष्टजित् सोमपाबाहुषर्द्यो ऊर्ध्वदन्वा प्रपेदा विरस्ता बृहस्पते परिदीयारथेन रक्षोहामित्रागुम् अपबाधमानः प्रभञ्जन् सेनाः प्रवृणो युधाजयन्नस्माकमेध्य विदारथानाम्
सैषु हस्तैः सनिषङ्गिभिर्वशे सर्गस्रष्टा सयुध इन्द्रो गणेन सगुंसुष्यजित्सोमपाबाहुषर्ध्यो ददन्वा प्रतिहिताभिरस्तात् बृहस्पते परिदीयारथेन रक्षोहामित्रागुम् अपबाधमानः प्रभञ्जन् सेना प्रवृणो युधाजयन्नस्माकमेद्य विदारदाना आशुशिशानो वृषभो न युग्मो घना घनः क्षोभणश्चर्षणीना सङ्क्रन्दनो निमिष एकवीरः शतगुंसेना अजयत् साकमिन्द्रः सङ्क्रन्दनेन निमिषेण जिष्णुना युत्कारेण दुश्चवनेन दृष्णुना तदिन्द्रेण जयत तत्सह द्वैयुधो नर इषुहस्तेन वृष्णा सैषु हस्तैः शनिषङ्गिभिर्वशे सर्गस्रष्टा सयुध इन्द्रो गणेन सगुंसृष्टजित्सोमपाबाहुषर्ध्योर्ध्वदन्वा प्रतिहिता बिरस्ता बृहस्पते परिदीयारथेन रक्षोहामित्रागुम् अपबाधमानः प्रभञ्जन् सेना प्रमृणो युधाजयन्नस्माकमेत्य वितारथानाम् आशुशिशानो वृषभो न युग्मो घना घनः क्षोभणश्चर्षणीनाम् सङ्क्रन्दनो निमिष एकवीरश्चतगुंसेन अजयत् साकमिन्द्रः सङ्क्रन्दनेना निमिषेण जिष्णुना युत्कारेण जुश्चवनेन धृष्णुना तदिन्द्रेण जयत तत्सह द्वैयुधो नर इषुहस्तेन वृष्णा स इषुहस्तैः सनिषङ्घिभिर्वशी सग्स्रष्टा सयुध इन्द्रो गणेन सगुंसृष्टजित्सोमपाबाहुषर्ध्योद्वदन्वा प्रपेदा विरस्ता बृहस्पते परिदीयारथेन रक्षोहामित्रागुम् अपबाधमानः प्रभञ्जन् सेना प्रमृणो युधाजयन्नस्माकमेद्य विदारधाना आशुशिशानो वृषभो न युग्मो घना घनः क्षोभणश्चर्षणीनाम् सङ्क्रन्दनो निमिष एकवीरः शतगुंसेन अजयत् साकमिन्द्रः सङ्क्रन्दनेन निमिषेण जिष्णुना युत्कारेण दुश्चवनेन धृष्णुना तदिन्द्रेण जयत तत्सह द्वैयुधो नर इषुहस्तेन वृष्णा सैषु हस्तैः सनिषङ्गिभिर्वशे सर्गस्रष्टा सयुध इन्द्रो गणेन सगुंसुष्यजित्सोमपाबाहुषर्ध्योद्वदन्वा प्रतिहिताभिरस्तात् बृहस्पते परिदीयारथेन रक्षोहामित्रागुम् अपबाधमानः प्रभञ्जन् सेना प्रवृणो युधाजयन्नस्माकमेद्य विदारदाना